कथम आधुनिकं संस्कृतकाव्यशास्त्रमधिकृत्य अनुसन्धानं प्रवर्तेत, नवीनाः संभावनाः कीदृश्यः तत्र भवेयुः इति अमुं विषयमवलम्ब्य अहं किञ्चित् विवेचनं करिष्ये। तत्र विगतयोः द्वयोः शतकयोः यत् साहित्यं विरचितं तत्रापि यथा मया उक्तं, काव्यशास्त्रे विपुलं साहित्यं साम्प्रतिकैः पण्डितैः विरचितं। तत्र यदि शोधकार्यं काव्यशास्त्रे दत्तरुचिभिः अनुसन्धातृभिः यदि करणीयं, तर्हि के ग्रन्थकाराः साम्प्रतिके आधुनिके वा काव्यशास्त्रे संस्कृते सन्ति, के च ग्रन्थाः सन्ति इति सर्वेक्षणं करणीयं। तस्य कृते स्रोतः सामग्री वर्तते। तस्याः स्रोतः सामग्र्याः दिङ्निर्देशमहं करोमि। मया सम्पादितं पुस्तकं वर्तते ए न्यू बिब्लियोग्राफी ऑफ अलङ्कारशास्त्र, प्रायशः 25 वर्षेभ्यः प्राक् प्रकाशितं। किन्तु तत्र काव्यशास्त्रे ग्रन्थानां या सूची दत्ता, तत्र नवीनाः ये ग्रन्थाः सन्ति तेषामपि सूची अत्र संगृहीता। अनन्तरं च आधुनिकसंस्कृतकाव्यशास्त्रसमीक्षणम् इति ग्रन्थः कश्चन वर्तते, डॉक्टर रमाकान्त पाण्डेयेन सम्पादितः, जगदीश पुस्तकालयः जयपुरम् इति प्रकाशनात् प्रकाशितः नवोत्तर 2000 वर्षे। अयमपि ग्रन्थः संस्कृतकाव्यशास्त्रम् आधुनिकं संस्कृतकाव्यशास्त्रं च विशिष्य विषयीकरोति। तो अणुं ग्रन्थम् अवलोक्यापि सूची निर्माणं कर्तुं शक्यते। नवीनः ग्रन्थः एकः सद्य एव प्रकाशितः विगते वर्षे त्रयोविंशत्युत्तर 2000 वर्षे 2023 तमे वर्षे 21वीं शताब्दी का संस्कृत साहित्य। अत्र मदीये प्रधान संपादकत्वे अयं प्रकाशितः। आचार्यः प्रवीण पंड्या वर्यः अस्य संपादकः वर्तते। अयम् अपि ग्रन्थः अत्यन्तमेव उपादेयः वर्तते। अत्रापि आधुनिके संस्कृत काव्यशास्त्रे ये ग्रन्थाः नवीनाः प्राप्यन्ते तेषां परिचयोऽपि दत्तः, सूची अपि तत्र प्राप्तुं शक्यते। तो इयं स्रोतः सामग्री वर्तते। अस्याः अवलम्बेन अनुसन्धातृभिः सन्दर्भसूची निर्मेया। सन्दर्भसूचीम् अधिकृत्य कस्मिन् विषये कस्मिन् ग्रन्थे तेषां विशिष्य रुचिः प्रवर्तते इति तैः निश्चयः करणीयः। बहवः ग्रन्थकाराः आधुनिके संस्कृतकाव्यशास्त्रे स्वकीयं कृतित्वं प्रगुणयन्ति। प्रायशः 25 ग्रन्थकाराणां सूची सम्मुखं मम वर्तते। तेषु सीतारामभट्टपर्वणीकरः ऊनविंश शतके अस्य जीवनकालः वर्तते। मुम्बुडु वेङ्कटराम नरसिंहाचार्यः अयमपि ऊनविंश शतके प्रादुर्भूतः। कृष्णावधूतः महान् दार्शनिकः ग्रन्थकारः वर्तते। विपुलं कृतित्वम् अस्य वर्तते। 37उत्तर-अष्टादशशततमे वर्षे अयं जनिम् अलभत। 1836 वर्ष मध्ये अयं प्रादुर्भूतः। विपुलं वाङ्मयम् अनेन संस्कृते विरचितम्। अंबिकादत्तव्यासः प्रथितः गद्यकारः वर्तते। शिवराज विजय उपन्यासः अनेन प्रणीतः, किन्तु गद्यकाव्यलक्षणविषयकः ग्रन्थः एकः अनेन निर्मितः। सः ग्रन्थः अत्यन्तं महत्त्वपूर्णः। ये लक्षणे येषाम् अनुसन्धान रुचिर्वर्तते, काव्यविधानां लक्षणमधिकृत्य यदि कार्यं कर्तुम् इच्छन्ति, तर्हि अयं ग्रन्थः परामृश्यः। गद्यकाव्यमीमांसा अंबिकादत्तव्यास प्रणीतः। हरिदास सिद्धांत वागीशः प्रसिद्धः नाट्यकारः वर्तते। बंगप्रदेशे जातः। बहुनि रूपकाणि तस्य वर्तन्ते। साहित्ये दर्पणमधिकृत्य तस्य टीकापि प्रथिता वर्तते, किन्तु अलङ्कारशास्त्रमधिकृत्य स्वतन्त्रोऽपि ग्रन्थः तस्य वर्तते। गजानन रामचंद्र कर्मलकर शास्त्री कश्चन विशिष्टः कविर्वर्तते। तस्य लोकमान्यालङ्कारः इति अलङ्कारशास्त्रग्रन्थः वर्तते। नवीना तत्र प्रवृत्तिर्विलसति। छज्जूरामशास्त्री अपि महाकविः वर्तते। तस्य काव्यबिन्दुः इति ग्रन्थः वर्तते। करपात्री स्वामी प्रथिताः सन्तः सन्ति, विचारकाः सन्ति, दार्शनिकाः सन्ति। तेषां भक्तिरसविषये अत्यन्तमेव गम्भीरः ग्रन्थः वर्तते।
एवमेव कपिलदेव द्विवेदी वर्यस्यापि भक्ति रसमादाय विवेचनं वर्तते। गोविंदचंद्र पांडेयः प्रथितः दार्शनिकः वर्तते। तस्य सौन्दर्यदर्शनम् अधिकृत्य ग्रन्थः वर्तते। ब्रह्मानंद शर्मा तेन नवीनः सिद्धान्तः साहित्यमीमांसायाः साहित्यशास्त्रे प्रवर्तितः। अमरनाथ पांडेय, शिवजी उपाध्याय, सीतानाथ आचार्य भवतामेव बंगप्रदेशस्य महान कवि वर्तते। आचार्योपि वर्तते। तस्य वक्रोक्ति मीमांसा प्रथिता वर्तते। काव्यशास्त्र विषये विपुलं कर्तृत्वं तस्य वर्तते। मौलिकं च चिन्तनम् अपि तस्य वर्तते। रामप्रतापः जम्मू विश्वविद्यालये आचार्यः आसीत्। तस्य चमत्कार मीमांसाम् अधिकृत्य ग्रन्थः वर्तते। चमत्कार सिद्धान्तस्य नवीनधिया तेन प्रतिपादनं कृतम्। अभिराज राजेंद्र मिश्र प्रथितः महाकविर्वर्तते। नाट्यकारः वर्तते। तस्य अभिराज यशोभूषणम् इति ग्रन्थः आधुनिक संस्कृत काव्यशास्त्रस्य महिमामयः कश्चन ग्रन्थः वर्तते। शतावधानी रा गणेश तस्यापि ग्रन्थः काव्यशास्त्रविषये वर्तते। एवमेव ममापि ग्रन्थः अभिनव काव्यालंकार सूत्रम् इति ग्रन्थः कश्चन वर्तते। हर्षदेव माधवस्यापि ग्रन्थः आधुनिकं संस्कृत काव्यशास्त्रम् अधिकृत्य वर्तते। एवं च प्रायशः पंचविंशति प्रायाः ग्रंथकाराः आधुनिके संस्कृत काव्यशास्त्रे सन्ति। यैः मौलिकं चिन्तनं प्रायशः विहितम् आधुनिके संस्कृत काव्यशास्त्रे। एतेषां ग्रन्थाः प्रायशः सुलभाः सन्ति। येषां रुचिः काव्यशास्त्रे वर्तते, आधुनिके संस्कृत काव्यशास्त्रे विशिष्य येषां रुचिर्वर्तते, तैः एते ग्रन्थाः अध्येतव्याः। तत्तद्ग्रन्थकारस्य ग्रन्थस्य ग्रन्थेषु परिलक्षितानां प्रवृत्तीनां च अहं संक्षेपेण विवेचनं करोमि। यथा मया उक्तं सीतारामभट्टपर्वणीकरः ऊनविंशशतकस्य प्रख्यातः ग्रन्थकारः वर्तते। महाकविर्वर्तते। कच्छवंश महाकाव्यम् अस्य प्रथितं वर्तते। एतेन दश प्रायः ग्रन्थाः साहित्यशास्त्रस्य प्रणीताः। तत्र मौलिकं चिन्तनं तथा न वर्तते। काव्यप्रकाशः प्रायशः मम्मटकृतः काव्यप्रकाशः अनुरतः, किन्तु नायिकावर्णने विस्तारः कृतः। साहित्यसारः अस्य ग्रन्थः वर्तते। साहित्यसुधा इति ग्रन्थः वर्तते। साहित्यतत्त्वं, साहित्यतरङ्गिणी, शृङ्गारलहरी, काव्यतत्त्वप्रकाशः, साहित्यचिन्तामणि, लक्षणचन्द्रिका, काव्यप्रकाशसारः इत्येते 10 ग्रन्थाः अस्य सीतारामभट्टपर्वणीकरस्य वर्तन्ते। प्रकरणग्रन्थाः सन्ति। काव्यशास्त्रस्य सर्वेपि सिद्धान्ताः अनेन विचारिताः। मुम्मुडु वेंकटराम नरसिंहाचार्यः ऊनविंशशतके प्रादुर्भूतः। 4 ग्रन्थाः अस्य प्राप्यन्ते। काव्योपोद्घातः, काव्यप्रयोगविधिः, काव्यसूत्रवृत्तिः, अलङ्कारमाला च। अत्रापि मौलिकं चिन्तनं, नवीनं नवाचारः किमपि तथा नास्ति, किन्तु परम्परायाः सातत्यं वर्तते। कृष्णावधूतः मौलिकः चिन्तकः वर्तते, दार्शनिकः वर्तते, महान् कविरपि वर्तते। तस्य मन्दारमरन्द चम्पू काव्यशास्त्रस्य महान् ग्रन्थः वर्तते। तत्र काव्यशास्त्रस्य सर्वेपि विषयाः संग्रहीताः सन्ति। नाट्यशास्त्रस्यापि प्रायशः सर्वे विषयाः अनेन तत्र संग्रहीताः। नवीनाः कोटयोपि अत्र तेन परिकल्पिताः। अन्ये अस्य ग्रन्थाः सन्ति। कृष्णावधूतस्य काव्यलक्षणसंग्रहः, सारस्वतालङ्कारसूत्राणि, रसप्रकाशः, काव्यनवनीतम्। काव्यनवनीते बह्व्यः नवीनाः परिकल्पनाः सन्ति। काव्यलक्षण, काव्यभेद, ध्वनिकाव्य, गुणीभूत व्यंग्य, ध्वनिकाव्यभेद, चित्रकाव्य, दृश्यकाव्य, गद्य पद्य लक्षण, महाकाव्यादि लक्षणम् इति सर्वेपि विषयाः अत्र अनेन विचारिताः। ध्वने वेदानां विपुलः विस्तारः अनेन कृतः। काव्यप्रकाशे प्रायशः भेदास्तदेकपञ्चाशत् शरेषयुगखेन्दवः इति 10,000 पञ्चपञ्चाशदुत्तरचतुश्शतं च इति एतावन्तः वेदाः काव्यप्रकाशे ध्वनेः मम्मटेन कृताः। अनेन तु 44,500 एकविंशतिसहस्रं 21,540 इति द्विगुणिताः वेदाः अनेन ध्वनेः प्रतिपादिताः। वेदानां विपुलः विस्तारः कृतः, किन्तु दार्शनिकं यत् चिन्तनं वर्तते तस्यापि उपयोगः अनेन विविधकाव्यकोटीनां व्याख्यानाय कृतः। जाति, स्मृति, अनुभव, भ्रम प्रमाण इत्यादि कोटीनां विचारं कृत्वा काव्यशास्त्रे एतेषां कथं विनियोगः वर्तते इति काव्यनवनीते अनेन कृष्णावधूतेन विचारितं। शब्दवृत्तीनामपि विपुलं विवेचनं, विस्तृतं विवेचनम् अनेन कृतं। केचन विषयाः प्रायशः काव्यशास्त्रे, पारंपरिके काव्यशास्त्रे न विचार्यन्ते, ते विषयाः अनेन गृहीताः। यथा कविसमय,
काव्यपाकः इति राजशेखरेण कविसमयस्य काव्यपाकस्य विवेचनं काव्यमीमांसायां कृतं। किन्तु मम्मटादिभिः आनन्दवर्धनादिभिः एतादृशाः विषयाः उपेक्षिताः, तेषां विवेचनं न कृतम्। अत्यन्तं महत्त्वपूर्णाः एते विषयाः सन्ति। कविसमयस्य काव्यपाकस्य प्रवृत्तीनां रीतीनां शय्या काव्यशय्या इति एतादृशीनां कोटीनाम् अनेन विचारः कृतः इति यत्र तत्र अस्य कृतित्वे नवीनता किञ्चित् परिलक्ष्यते। नायक-नायिका भेदेपि अस्य मतिः प्रगल्भते। कोटीनां भेदानां विस्तारः अनेन कृतः। अन्ये सर्वेपि विषयाः अनेन काव्यनवनीताख्ये ग्रन्थे सङ्गृहीताः सन्ति। अलङ्काराणां, काव्यदोषाणां, रीतीनां, गुणानां च विचारः विशिष्य कृतः। शब्दवृत्ति विवेचनम् अस्य विशिष्यते। विस्तरेण विवेचनम् अनेन शब्दवृत्तीनां कृतम्। रसाभास निरूपणे नवीनाः कोटयः अनेन परिकल्पिताः। रसाभासस्य साम्प्रतिकत्वम् अनेन उपपादितम्। आचार्यैः प्राचीनैः रसाभासस्य यथा विवेचनं कृतं तस्य विस्तारः अनेन कृतः। एवमेव कविसमयनिरूपणेऽपि नवीनाः अत्र कोटयः अनेन तत्र सन्निवेशिताः इति अयं महत्त्वपूर्णः ग्रन्थकारः वर्तते। अस्य ग्रन्थाः लभ्यन्ते पुण्यपत्तनस्थ बेङ्गलूरस्थ पूर्णप्रज्ञसंशोधनमन्दिरतः अस्य ग्रन्थाः प्रकाशिताः सन्ति। महत्त्वपूर्णः कविः विचारकश्च वर्तते। येषां काव्यशास्त्रे आधुनिके काव्यशास्त्रे रुचिः तैः कृष्णावधूतस्य कृष्णकवेर्वा ग्रन्थाः अवश्यम् अध्येतव्याः। हरिदाससिद्धान्तवागीशस्तु सुविदितः। साहित्यदर्पणस्य अस्य टीका प्रायशः अधीयते, किन्तु काव्यकौमुदी इति ग्रन्थः अस्य वर्तते। एवमेव कालीपदतर्काचार्योऽपि बङ्गप्रदेशे महान् कविः वर्तते, रूपकारः वर्तते। तस्य काव्यचिन्ता काव्यपरिणतिः इति ग्रन्थद्वयं वर्तते आधुनिककाव्यशास्त्रस्य। विशिष्टाद्वैत मताचार्यः अनन्ताचार्यः दक्षिणभारते प्रादुर्बभूव। अनेनैव मुम्बय्याम् अनन्ताचार्य प्राच्यविद्या शोध संस्थानम् अनन्ताचार्य इंस्टिट्यूट ऑफ रिसर्च इति संस्था स्थापिता। कविसमयकल्लोलः इति अस्य ग्रन्थः वर्तते। तत्र कविसमयस्य विशिष्य विस्तरेण विवेचनं कृतम्। गजानन रामचंद्र शास्त्री कल्मलकरः विशिष्टः कविः वर्तते विंशशतकस्य। अस्य लोकमान्यालङ्कारः इति ग्रन्थः वर्तते। अलङ्कारशास्त्रस्य ग्रन्थः वर्तते। अत्र नवीना काचन प्रवृत्तिः दृश्यते। लोकमान्यालङ्कारे अनेन सोपज्ञानि उदाहरणानि दत्तानि। तेषु सर्वेषु उदाहरणेषु बालगंगाधर तिलकस्य लोकमान्यस्य प्रशस्तयः जीवनचरितं च वर्णितम्। तेन लोकमान्य तिलक चरितमपि अत्र सम्पूर्यते। काव्यशास्त्रस्य अलङ्काराणां सर्वेषामपि उदाहरणानि तत्रैव दीयन्ते इति युगोचितं स्वरूपम् उदाहरणानाम् अनेन प्रकटीकृतं। प्रायशः अस्माकं काव्यशास्त्रग्रन्थेषु यानि यादृशानि उदाहरणानि दीयन्ते तानि शृङ्गाररसभूयिष्ठानि सन्ति। आधुनिकीं रुचिं तथा ते न सर्व आधुनिक रुचिदृष्ट्या तथा ते सर्वथा अनुकूलानि न भवन्ति इति आधुनिक रुच्यनुकूलानि उदाहरणानि नवीनानि अनेन दत्तानि इत्येव अत्र नावीन्यम्। अन्यथा लक्ष्येषु तथा नावीन्यं न वर्तते इति लोकमान्यालङ्कारः गजानन रामचंद्र शास्त्री कल्मलकरस्य ग्रन्थः वर्तते। अंबिकादत्तव्यासस्य गद्यकाव्यमीमांसा इति ग्रन्थः वर्तते। अत्र काव्यशास्त्रस्य विषयाः सर्वे नैव गृहीताः, केवलं गद्यकाव्यस्य स्वरूपम् अनेन विचारितं। विस्तरशः गद्यस्य भेदाः अनेन निरूपिताः। गद्यस्वरूपं गद्यकाव्यस्य लक्षणं गद्यकाव्यभेदाः विस्तरेण अनेन निरूपिताः। तत्र नवीनता वर्तते। गद्यकाव्ये अस्माकं प्राचीने काव्यशास्त्रे कथा आख्यायिका इति भेदद्वयं विचारितम्। अंबिकादत्तव्यासस्य एतत् मन्तव्यं वर्तते यत् कथा आख्यायिका इति भेदद्वयं भवतु, किन्तु या कथा वर्तते सा कथा एवं रचनीया यथा आधुनिकस्य उपन्यासस्य तत्र संग्रहः जायेत। तेन आधुनिकस्य उपन्यासस्यापि लक्षणं तेन अन्तर्भावितं कथायां। या कथा वर्तते सैव उपन्यासः इति तस्य प्रतिपाद्यं वर्तते। तेन कथायाः बाणभट्ट प्रतिपादिता बाणभट्ट प्रवर्तिता या रीति वर्तते सा सर्वथा ग्राह्या न वर्तते। तत्र शब्दजालम् अत्यन्तं विपुलं वर्णनानां विस्तारः भवति, तत् परित्याज्यम् इति तस्य कथनं वर्तते। कारिकासु अयं ग्रन्थः वर्तते, विरचितः वर्तते।
शब्दजाल प्रधानम यद दूरान्वय समन्वितम अत्यंत वर्णनम वापि स्वभावोक्ति विवर्जितम उत्साहोच्छेदकम यच्च कथा दौर्बल्य कारकम बाहुल्यम रूपकोत्प्रेक्षादीनाम न गुणिनाम मतम गद्यैर्विद्योतितम यत् स्यात् गद्य काव्यम तदीरितम रूपकादीनाम अलंकाराणाम बाहुल्यम तत्र नैव करणीयम वर्णनानां विस्तारः तथा न भवेत् कथा सूत्रम अविच्छिन्नं भवेत् कथा रसः स्यात् इति यदि एतादृशी कथा लिख्यते तर्हि तदेव सैव कथा उपन्यास पदेनापि व्यपदेष्टुं शक्यते उपन्यास पदेनापि तदेव परिकथ्यते यथा कादम्बरी यद्वा शिवराज विजयो मम यथा कादम्बरी तथैव मम शिवराज विजयः एतादृशानां ग्रन्थानाम् उपन्यासपदेनापि व्यपदेशः भवितुमर्हति इति कृत्वा आधुनिकः यः उपन्यासः नॉवेल् इति यः वर्तते नॉवेल् इति उपन्यासः अस्माकं हिंदी भाषायाम् उपन्यास नॉवेल् इत्यस्य कृते उपन्यासः इति शब्दः प्रचलति तो स एव शब्दः उपन्यास शब्दः नॉवेल् इत्यस्य ग्रन्थे नॉवेल् इत्यस्य अर्थे इत्यर्थे अनेन तत्र गृहीतः अंबिकादत्त व्यासेन तेन कथायाः उपन्यासस्य च समन्वयः अनेन तत्र विहितः इति तत्र नवीनता वर्तते अतएव अस्य शिवराज विजय उपन्यासोऽपि वक्तुं शक्यते कथापि वक्तुं शक्यते ब्रह्मानंद शुक्ल सर्वथा अभिनवान् विचारान् प्रत्यपीपदत् काव्यशास्त्रे तस्य ग्रन्थत्रयं ज्ञायते प्रायशः सुलभं वर्तते आधुनिकः अयं ग्रन्थकारः वर्तते विंशशतकस्यैव ग्रन्थकारः वर्तते अस्माभिः असकृत् साक्षात् कृतः सम्मेलनेषु विद्वत् सम्मेलनेषु अभिनव रसमीमांसा काव्यसत्यालोकः रसालोचनम् इति ग्रन्थत्रयम् अस्य वर्तते अस्य सिद्धान्तः या मार्क्सवाद विचारधारा वर्तते वामपंथ विचारधारा या वर्तते लेफ्टिस्ट थ्योरी ऑफ लिटरेचर तां सरणिम् अनुहरति अयमेव केवलम् एतादृशः ग्रन्थकारः आधुनिके काव्यशास्त्रे वर्तते येन मार्क्सस्य सिद्धान्तम् आधारीकृत्य संस्कृते काव्यशास्त्रं नवीनं विरचितम् तस्य सिद्धान्तं किं वर्तते यत् सत्यस्य अनुभूतिरेव काव्यानुभूतिः काव्ये सत्यस्य चित्रणं भवेत् सत्यं नाम किं ये शोषकाः दलिताः सन्ति निम्नवर्गीयाः जनाः सन्ति तेषां जीवनस्य यथार्थं चित्रणं करणीयं तदेव साहित्यस्य काव्यस्य वा सत्यं वर्तते यत्र यत्र सत्यस्य अनुभूतिः वर्तते तत्र तत्र सौन्दर्यानुभूतिर्वर्तते तो सत्यानुभूतिरेव सौन्दर्यानुभूतिः और सा एव काव्यानुभूतिः इति इक्वेशन् अस्य साहित्ये अस्य सिद्धान्ते समुन्मिषति शब्दार्थवर्ति सत्यस्य सुंदरम प्रतिपादनम काव्यस्य लक्षणं ज्ञेयं सत्यस्यात्र विशेषता काव्ये सत्यस्य प्रतिपादनं भवेत् यत् सत्यं वर्तते जीवनस्य जनानां जनजीवनस्य यत् सत्यं वर्तते तस्य प्रतिपादनं भवेत् सत्यानुभूतये सामान्यजनानां जीवनसङ्घर्षः निरूपणीयः इत्यपि अस्य अभिप्रायः तत्र अभिव्यज्यते त्रिविधं सत्यं तेन प्रतिपादितम् प्राकृतः आर्थ हृदयजश्च तत्र अनुभूतिरपि भवति सामान्यजनानां या भावना भवन्ति यह जीवनसङ्घर्षः भवति तत्र अनुभूतयः भवन्ति भावाः भवन्ति तथैव भावानुभूतिः रसानुभूतिः तत्र भवेत् किन्तु सा एव रसानुभूतिः वस्तुतः सत्यानुभूतिः भवेत् इति त्रिविधं सत्यं प्रतिपाद्य मुक्तेः स्वरूपम् अयं प्रतिपादयति तो शोषितानां मुक्तिरेव वास्तविकी मुक्तिः साहित्ये शोषितानां मुक्तिः कथं भवेत् तेषां तत्र शासनं कथं स्थाप्येत इति दिक् साहित्येन प्रदर्शनीया शोषितानां जनानां डाउन ट्रोडन इति ये जनाः सन्ति प्रोलेटेरियत् जनाः सन्ति तेषां वास्तविकी मुक्ति तेषां मुक्तिरेव वास्तविकी मुक्तिः श्रम एव आराध्य देवः इति अस्य सिद्धान्तः वर्तते एवमेव सर्वथा नवीनं काव्यशास्त्रमयम् आनयति ब्रह्मानन्दशुक्लः विचारणीयः वर्तते विवादास्पदमपि अयं जातः विवादः अस्य सिद्धान्तान् अधिकृत्य संजातः पंडित समाजे किंतु गंभीरालोडनं विहाय मार्क्सवाद दर्शनस्य अनेन साहित्य सिद्धान्तः स्वकीयः प्रतिपादितः विचारणीयः असौ वर्तते अमरनाथ पाण्डेयः काशी विद्यापीठे आचार्यः आसीत् सुकविः वर्तते काव्य सिद्धांत कारिका इति तस्य ग्रन्थः वर्तते तत्र काव्य प्रयोजनं काव्य स्वरूपं कविगुणः काव्य सत्यं काव्य सौन्दर्यं काव्य भाषा इत्येते विषयाः प्रतिपादिताः किन्तु नवीना विषयाः अपि अनेन गृहीताः यथा काव्यबिम्बः इमेजरी
इमेजरी इति यः पाश्चात्य काव्यशास्त्रे पदार्थः भवति, काव्यबिम्बः इति हिंदी भाषायां संस्कृते वा कथ्यते, तस्य विवेचनम् अनेन कृतं। तत्र अस्माकम् अलङ्कार दर्शने स्वभावोक्तिः, अन्ये च केचन अलङ्काराः रूपकादयः तत्र इमेजरीम् अनुहरन्ति, काव्यबिम्बं ते प्रादुर्भावयन्ति, किन्तु तोलनिकम् अध्ययनं तुलनात्मकं तारतमिकं वैशिष्ट्यं काव्यबिम्बस्य अलङ्काराणां च विवेचयितुं शक्यते। इयं कापि दिक् अनेन आविष्कृता। कला प्रयोजनम् इति नवीनः विषयः अनेन विचारितः स्वकीये ग्रन्थे। काव्ये लोकव्यवहार समन्वितिः इति, लोकव्यवहारस्य कथं समन्वयः, लोकजीवनस्य कथं समन्वयः जायेत काव्ये इत्यपि अयं विषयः अनेन विचारितः। केचन विषयाः अस्य ग्रन्थे नवीनाः सन्ति, ते अवधेयाः सन्ति। चमत्कार विचार चर्चा इति ग्रन्थः रामप्रतापेन प्रणीतः। तत्र विश्वेश्वरेण त्रयोदशे शतके 13th सेंचुरी मध्ये चमत्कार चंद्रिका इति ग्रन्थः प्रणीतः। तत्र काव्ये चमत्कार एव सारभूतं तत्त्वं वर्तते इति तस्य सिद्धान्तः, चमत्कार एव काव्यस्य आत्मा इति तस्य सिद्धान्तः वर्तते। तो तमेव सिद्धान्तम् आधारीकृत्य चमत्कार विचार चर्चा इति चमत्कारस्य नानाकोटीनां प्रतिपादन पुरस्सरं रामप्रतापेन चमत्कार विचार चर्चा इति ग्रन्थः प्रणीतः। तत्र त्रयः अनुच्छेदाः सन्ति, 65-शतं कारिका तत्र सन्ति। सोदाहरणं चमत्कार स्वरूपम् अनेन प्रतिपादितं, चमत्कार भेदाः अपि अनेन प्रतिपादिताः। साहित्य दर्पणकारेणापि चमत्कार तत्त्वस्य प्रतिपादनं कृतम्। अद्भुतरस एव साहित्यस्य आत्मभूतः वर्तते इति तस्य साहित्य दर्पणकारस्य यः पितामहः नारायणः आसीत्, तस्य मन्तव्यम् अभवत्। अयं सिद्धान्तः अनेन पुनः उत्थापितः इति अस्य अवदानम् आधुनिकं संस्कृतकाव्यशास्त्रमधिकृत्य वर्तते। आचार्य रेवाप्रसादः द्विवेदी महान् शास्त्रकारः, महाकविः, विचारकः, दार्शनिकः, चिन्तकश्च वर्तते। अस्य विंशशतकस्य वस्तुतः आचार्य रेवाप्रसाद द्विवेदिनः गणना भामह, दंडी, वामन, अभिनव गुप्त, मम्मट, रुद्रटादीनां या अत्यन्तमेव ऊर्जस्विनी परंपरा वर्तते साहित्यशास्त्रस्य, तस्या परंपराया प्रथमपङ्क्तौ एव करणीया वर्तते। एतादृशी साहित्य विभूति वस्तुतः आचार्य रेवाप्रसाद द्विवेदिनः कृतित्वे वर्तते। अस्य ग्रन्थाः सन्ति, बहवः ग्रन्थाः सन्ति। तेषु काव्यालङ्कारकारिका प्रथमः ग्रन्थः वर्तते, अत्यन्तमेव प्रौढः ग्रन्थः वर्तते। सर्वथा नवीनं चिन्तनम् अनेन कृतम्। अलङ्कारशास्त्रमधिकृत्य अलङ्कारतत्त्वस्य यथा मर्मोद्भेदनम् अनेन कृतं, तेन यादृश्यां प्रौढ भाषायां सकल शास्त्र समन्वय पुरस्सरं नव्यन्याय शैल्याम् अयं ग्रन्थः प्रणीतः। एकस्यैव अस्य ग्रन्थस्य यदि सम्यक् अभ्यासः क्रियेत तर्हि सकल शास्त्र पारावार पारंगतत्वम् अधिगम्येत। काव्यालङ्कारकारिका इति प्रसिद्धः ग्रन्थः वर्तते, सटीकः उपलभ्यते, नाना संस्करणेषु प्रकाशितः वर्तते। कालिदास संस्थानं वाराणसीतः। नाट्यानुशासनम् इति अपरः ग्रन्थः वर्तते, साहित्य शारीरकम्। साहित्यालङ्कारः अस्य नवीनतमः ग्रन्थः वर्तते। ये सिद्धान्ताः काव्यालङ्कारकारिकायां प्रतिपादिताः, तेषां विकासः साहित्यालङ्कार इति ग्रन्थे आचार्येण विहितः। सौन्दर्य पंचाशिका इति 50 कारिकाः अस्मिन् ग्रन्थे सन्ति। सौन्दर्यस्य स्वरूपं, सौन्दर्यानुभूतेः स्वरूपम् अत्यन्तं गम्भीरया तात्विकदृष्ट्या सौन्दर्य पंचाशिकायाम् अनेन विचारितं। वस्तुतः एकैकं ग्रन्थम् अवलम्ब्यैव होराद्वयपर्यन्तं विचारः कर्तुं शक्यते। एतादृशाः प्रौढाः ग्रन्थाः अस्य आचार्यस्य रेवाप्रसाद द्विवेदिनः सन्ति। मया केवलं दिङ्मात्रनिर्देशः विधीयते। अहमागमः इति अपरः ग्रन्थः अस्य वर्तते। इति प्रायशः 6 ग्रन्थाः अस्य काव्यशास्त्रविषयकाः, सौन्दर्यशास्त्रविषयकाः ज्ञायन्ते। अस्य नवीना या अवधारणाः सन्ति, नवीना सिद्धान्ताः आचार्यस्य ये सन्ति, तेषु चतुर्धामवादः, चत्वारि धामानि अनेन काव्यशास्त्रस्य प्रतिपादितानि। तत्र कश्मीरधाम इति वर्तते, धाराधाम इति वर्तते, काञ्चीधाम इति वर्तते, चतुर्थं च धाम वर्तते काशी। इति चतुर्णां धाम्नां परिकल्पना अनेन कृता। एतानि चत्वारि धामानि काव्यशास्त्रस्य महताम् आचार्याणां
लीला भूमय अभूवन् इति कृत्वा चतुर्धामवादः अनेन प्रतिपादितः। अलम ब्रह्मवादः इति अपरः अस्य सिद्धान्तः वर्तते। अत्र अलङ्कार एव ब्रह्मभूतं तत्त्वं वर्तते। अलम् इति पदेन उत्पन्नं यत् अलङ्कार पदं वर्तते तेन साहित्यस्य आत्मभूतं जीवात्मभूतं तत्त्वं परिलक्ष्यते इति अलम ब्रह्मवादः अस्य वर्तते। पंचकल्पवादः इति अपरः वादः आचार्यस्य वर्तते। पंचकल्पानां परिकल्पना अनेन विहिता। पूर्णता कल्पः, गुणकल्पः, लक्षणकल्पः, अलम तु कल्पः, साहित्यकल्पश्चेति पंचकल्पाः सन्ति। पंच वस्तुतः पंच प्रस्थानानि एतानि सन्ति इति वक्तुं शक्यते। स्वकीयम् अलम अलम तु कल्पः इति तस्य यः कल्पः वर्तते सः तस्य स्वकीयः सिद्धान्तः वर्तते। अन्येषाम् आचार्याणां ये सिद्धान्ताः सन्ति तेषाम् अनेन अत्यन्तमेव गंभीरदृशा तलावगाहिनी समीक्षा कृता। प्रतिभा एव केवलं काव्यस्य कारणम् इति अस्य सिद्धान्तः वर्तते। काव्यालङ्कारकारिकायाम् इयं कारिका वर्तते। कारणं प्रतिभा काव्ये सा चार्थ प्रतिभासनम्। काव्य कारणं केवलं प्रतिभा वर्तते, अर्थ प्रतिभासनमेव प्रतिभा। प्रज्ञा कादम्बिनी गर्भे विद्युदुद्योत सोदरम्। प्रज्ञा कादम्बिनी गर्भे विद्युत सदृशं परिस्फुरन्ती प्रतिभा भवति इति प्रतिभायाः आविष्करण प्रक्रिया अनेन एतादृशी प्रतिपादिता। षड्भेदा प्रतिभायाः अनेन विचारिताः सन्ति। ते अत्यन्तमेव गंभीरया दृष्ट्या तात्विक दृष्ट्या युक्ति पुरस्सरं षड्भेदा अनेन विचारिता प्रतिपादिता सन्ति। स्वभावोपपादिता, चरणोपपादिता, अभ्यासोपपादिता, योगोपपादिता, अदृष्टोपपादिता, विशिष्टोपपादिता इति षण्णां प्रतिभानां विवेचनम् आचार्यः कृतवान्। केवलं मध्यमा वागेव काव्यम् इति अस्य राद्धान्तः वर्तते। या वैखरी वाग् वर्तते यामाश्रित्य शब्दार्थौ सहितौ काव्यम् इति इत्येतादृशानि लक्षणानि आभामहात् आममटाच्च आचार्यैः प्रणीयन्ते तस्याः सर्वस्याः परम्परायाः अनेन खण्डनं विहितं। या मध्यमा वाक् वर्तते यत्र शब्दार्थौ विश्रान्तौ स्तः युग्मरूपेण सैव वस्तुतः वाक् वर्तते। अन्यत् सर्वं तस्या एव विवर्तभूतं वर्तते इति वास्तविकी मध्यमा वाक् मध्यमायां वाचि एव काव्यत्वं विश्रान्तं भवति इति अस्य सिद्धान्तः वर्तते। काव्यस्य प्रयोजनं वस्तुतः किमपि न भवति। परमार्थदृशा तु काव्यस्य प्रयोजनं न भवति। यथा परमेश्वरः लीलायै जगत् रचयति तत्र विशिष्टं किमपि प्रयोजनं न भवति। लीला एव तस्य वर्तते जगत् सर्वम्। एवमेव काव्यं नाम कवे लीलाभूतं वर्तते। तत्र किमपि प्रयोजनं नैव परमार्थधिया गवेषणीयं। किन्तु व्यवहारदृशा काव्यस्य अवान्तर प्रयोजनानि नाना प्रयोजनानि भवितुमर्हन्ति इति काव्यप्रयोजनं द्विधा अनेन प्रतिपादितं। परमार्थदृष्ट्या तु लीलारूपं वर्तते काव्यं, तत्र प्रयोजनं नैव भवेत्, किन्तु व्यवहारदृष्ट्या नाना प्रयोजनानि तत्र भवितुमर्हन्ति। युगस्य आवश्यकतायाः पूर्तिः इति एकं प्रयोजनं। युगाय कश्चन मन्त्रः देयः, युगमन्त्रः नवीनः देयः इति प्रयोजनं भवितुमर्हति। यथा रघुवंशमहाकाव्यं तेन कालिदासेन महाकाव्यं यद् निर्मितं तत्र स्वकीयस्य युगस्य आवश्यकतायाः पूर्तये तेन एतादृशं महाकाव्यं प्रणीतं। भारविणापि किरातार्जुनीयं यद् महाकाव्यं प्रणीतं, अर्जुनस्य चरित्रं यथा तत्र उपस्थापितं, तेन युगानुकूलः नायकः तेन आविष्कृतः इति युगावश्यकता पूर्तिः इति एकं प्रयोजनम्। अधर्म प्रसारे सति धर्मरक्षायै काव्यं भवेत् इति अपरं प्रयोजनम्। तस्य उदाहरणं रेवाप्रसाद द्विवेदिना दत्तं रामचरितमानसम्। यदा यदा धर्मस्य हानिर्भवति तदा तदा महाकविः कश्चन एतादृशं महाकाव्यं रचयति। यथा तुलसीदासेन रामचरितमानसं प्रणीतम्। पुरुषार्थचतुष्टयावाप्तये काव्यं भवति इति अपरं प्रयोजनम्। पुरुषार्थबोधः धर्मार्थकाममोक्षाणां प्राप्तये काव्यं भवति इति तु भामहेनापि कथितं, तदपि आचार्येण स्वीकृतं। राष्ट्रदेवतायाः प्रबोधाय काव्यं भवेत् इति नवीनं प्रयोजनं तेन परिकल्पितं। राष्ट्रभावनायाः जागरणं भवेत् काव्येन, राष्ट्रदेवतायाः प्रबोधः जायेत चेतसि इति एतादृशं प्रयोजनं काव्यस्य अनेन प्रतिपादितं।
आचार्यस्यैव रेवप्रसाद द्विवेदीवर्यस्यैव उत्तरसीताचरितं यद् महाकाव्यं वर्तते तदत्र निदर्शनं वक्तुं शक्यते। यतोहि तत्र सीतायाः यादृशं चरित्रं निर्मितं परिकल्पितं चित्रितं वा तच्चरित्रं सीतायाः राष्ट्रदेवतायाः स्वरूपमेव समावेशयति। सीता तत्र राष्ट्रदेवी रूपेण चित्रिता। रसिकानां तृप्तये आनन्दाय ब्रह्मानंद सहोदर भूतं काव्यं भवति इत्यपि प्रयोजनं काव्यस्य वर्तते एव इति प्रायशः 6 अवान्तर प्रयोजनानि आचार्येण प्रतिपादितानि काव्यालंकारकारिकायाम्। अयं तस्य सिद्धान्तः वर्तते। अलङ्कारस्य अलङ्कारतत्त्वस्य सर्वातिशायि तत्त्वरूपेण प्रतिपादनम् आचार्येण कृतम्। अलम भावो हि अलङ्कारः स च सौन्दर्य तत्कृतोः विभक्तात्मा बभूर्जीव ब्रह्मणोश्चित् घनो यथा। यथा ब्रह्मणा विवर्तभूतं जगत् वर्तते तथैव अलङ्कार तत्त्वं ब्रह्मभूतं तत् तत्त्वं वर्तते। अलम भावानुभूतिरेव काव्यानुभूतिः तदेव स एव अलङ्कारः इति अस्य सिद्धान्तः वर्तते इति अलङ्कार तत्त्वस्य दार्शनिकी भूमिका अनेन प्रतिपादिता। तत्र आगम शास्त्रेषु अलङ्कार तत्त्वम् अने निरूपितं वर्तते इत्यपि अस्य मतं वर्तते। अग्निपुराणे अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् इत्यादि कारिकासु तत्र अहमागमस्य नवीनं प्रतिपादनं कृतम् इति किंचित नवीनम अनुसंधानं विधाय आचार्य द्विवेदिना प्रतिपादितम्। ये ग्रंथा तस्य सन्ति ते सर्वे अत्यन्तमेव सूक्ष्मेक्षिकया अनुशीलनीया भवन्ति येषां रुचिः आधुनिके काव्यशास्त्रे वर्तते। अविराज यशोभूषणम् उपादेयः ग्रन्थः वर्तते। प्रायशः प्रकरण ग्रन्थः अयं वर्तते। काव्यशास्त्रस्य सर्वेपि सिद्धान्ताः सर्वाः अपि कोटयः सर्वे वा विषयाः अत्र संग्रहीताः सन्ति। काव्य प्रकाशे ये विषयाः सन्ति ते सर्वे अत्र संग्रहीताः सन्ति। पंच उन्मेषाः अत्र सन्ति। पंचसु उन्मेषेषु सर्वे विषयाः अभिराज राजेंद्र मिश्रेण अत्र विचारिताः। परिचयोन्मेषः, शरीर तत्वोन्मेषः, आत्म तत्वोन्मेषः, निर्मिति तत्वोन्मेषः, प्रकीर्ण तत्वोन्मेषः इति पंचसु उन्मेषेषु काव्यस्य रचना प्रक्रिया, काव्य शरीरम शब्दार्थो काव्य शरीरम, काव्यस्य आत्मा, काव्यस्य निर्मितिः, काव्य रचना प्रक्रिया, तत्र नाना विधाः कथं भवन्ति इति विषया अनेन विराज यशोभूषणे प्रतिपादिताः। काव्यस्य मम्मटेन परिकल्पिताः ये भेदाः सन्ति उत्तम मध्यमाधम इति भेदत्रयं यत् काव्यस्य मम्मटेन कृतं तस्य खण्डनं कृत्वा अनेन सरदयास्वाद्यं कोविदास्वाद्यं लोकास्वाद्यं चेति त्रयः काव्यभेदाः प्रतिपादिताः। इमे तर्कसम्मताः भेदाः सन्ति। तो रसप्रधानं यत् काव्यं भवति सरदयास्वाद्यं भवति। यत् पंडितैः आस्वाद्यं भवति शास्त्राणाम् अनुशीलनं विशिष्य यत्र स्फुरति तादृशं काव्यं कोविदास्वाद्यं भवति, पंडितास्वाद्यं भवति। यत् साधारण जनानामपि येन रञ्जनं जायेत तादृशं काव्यं लोकास्वाद्यं भवति इति त्रिधा काव्यभेद व्यवस्थापनम् अनेन विराज राजेंद्र मिश्रेण कृतम्। अस्य सिद्धान्तः शाश्वतिकतावादः वर्तते। इटर्नलिज्म साहित्यं काव्यं वा शाश्वत मूल्यानां स्थापनायै भवति। तत्र यत् जीवनं निरूप्यते तेन शाश्वत मूल्यानाम् आदर्शानां रक्षा भवति इति अस्य कथनं वर्तते। एतदेव शाश्वतिकतावाद इति व्यपदेशः अनेन अस्य सिद्धान्तस्य विहितः। निर्मिति तत्वोन्मेषः यः वर्तते अस्य अभिराज यशोभूषणे तत्र तिस्रा निर्मितयः 3 टाइप्स ऑफ कंपोजिशंस अनेन प्रतिपादिताः। बन्धाश्रिताः, इन्द्रियाश्रिताः, नवनिर्मितयश्च। बन्धस्य स्वरूपं कुन्तकेन वक्रोक्तिजीविते अभिनवभारत्यां च अभिनवगुप्तेन प्रतिपादितम्। आचार्येण भरतेनापि 16 अध्याये नाट्यशास्त्रे काव्यबन्धास्तु कर्तव्याः 36 लक्षणान्विताः इति बन्धस्य तत्र निरूपणं कृतं। तो बन्ध इति यद् भवति स्ट्रक्चर संरचना इति यत् तत्त्वं भवति काव्यस्य तत् तत्त्वमाश्रित्य बन्धाश्रिताः निर्मितयः भवन्ति। इन्द्रियाश्रिताः निर्मितयः भवन्ति। यत्र ऐन्द्रियबोधः इन्द्रियाणाम् अनुभूतयः यत्र समावेश्यन्ते तादृशाः बन्धाश्रिताः
तादृशा इन्द्रियाश्रिताः निर्मितयः भवन्ति और नवनिर्मितयश्च भवन्ति। आधुनिके साहित्ये ये नवीनाः विधाः सन्ति तेषाम् अत्र तासां नवीनविधानाम् अत्र सङ्ग्रहः नवनिर्मितिविचारे अनेन विहितः। नवनिर्मितिषु लिपिरूपकं गजल काव्यम, हाइकू काव्यम, शिजो काव्यम, तांका काव्यम इति वैदेशिक साहित्यम आश्रित्य प्रवर्तिता हर्षदेव माधवादिभिः कविभिः प्रवर्तिता याः विधाः सन्ति तासां संग्रह अनेन नवनिर्मितिषु विहितः। तो तासां लक्षणान्यपि अनेन सौदाहरणम् अत्र विवेचितानि इति काचन नवीनता अत्र वर्तते। लोक साहित्यम आश्रित्य भव्याः नवीनाः विधाः साम्प्रतिके साहित्ये प्रवर्तिताः भवन्ति। तासां नवीनविधानामपि अनेन लक्षणानि सोदाहरणम् अत्र दत्तानि। तत्र कज्जलिका कलज्जलिका इति कजरी गीतं, नक्तकम् इति नक्ता गीतं, प्रचारकम् इति पचरा गीतं, वटुक गीतम् इति बरुआ गीतं, यज्ञोपवीत गीतं, सूतकम् इति सोहर इति भोजपुर प्रदेशेषु उत्तर प्रदेशेषु सोहर इति प्रसूतिका गीतं गीयते। एवमेव बहूनि नवीन गीत विधा गीत बहूनि नवीन गीतानि गीत विधाश्च अनेन फाल्गुनिकं फगुआ होली गीतं वा रसिकं रसिया गीतं स्कंदहारियं कहरवा ओष्ठहारियं ऊटहरा चैत्रकं चेता इति बहूनि नवीन गीतानि अत्र विचार्य तेषां गीतविधानां लक्षणानि परिकल्प्य सोदाहरणं विवेचनं तेषां कृतम् इति गजल काव्यस्यापि विवेचनं लक्षणं च अनेन विहितम् इति विधा प्रतिपादन दृष्ट्या नवीना विधा या आधुनिके संस्कृत साहित्ये प्रयुज्यन्ते कविभिः तेषां लक्षणानि पुरातने काव्यशास्त्रे न प्राप्यन्ते इति अस्मिन् ग्रन्थे विशद्य सविस्तरं नवीन विधानां लक्षणं कृतम्। रसमीमांसा इति अपरः ग्रन्थः अभिराज राजेन्द्र मिश्रस्य वर्तते। तत्र त्रिषु परिच्छेदेषु रस सिद्धान्तस्य सर्वांगीणं विवेचनं कृतं। नवीनता तत्र तथा नास्ति। स्वामी कर्पात्री महोदयः दार्शनिकः वर्तते, महान् पंडितः वर्तते, वाराणसेयः। तेन गौड़ीय भक्ति संप्रदायमाश्रित्य नवीनः ग्रन्थः प्रणीतः भक्तिरसार्णवः। भक्तिरसार्णवः प्राप्येत येषां गौड़ीय भक्ति संप्रदाये चैतन्य संप्रदाये गौड़ीय भक्तिमाश्रित्य गौड़ीय भक्ति संप्रदाये यद् भक्तिशास्त्रं रसशास्त्रं काव्यशास्त्रं वा विकसितम् उज्ज्वल नीलमणि प्रभृति ग्रंथेषु रूप गोस्वामीनां ग्रंथेषु वा तस्य विकासः विंश शतके कथं जातः इति ये अध्ययनं कर्तुम् इच्छन्ति तैः भक्तिरसार्णवः इति अयं ग्रन्थः अध्येयः। एते महान्ताः दार्शनिकाः सन्ति। भक्तेः भक्तिरसस्य तात्विकं स्वरूपम् एतैः अत्र विचारितं। ये प्राचीनाः शास्त्रकाराः मम्मटादयः भक्तिरसं न स्वीकुर्वन्ति तेषां खण्डनं विशद्य अनेन कृतं। माधुर्य भक्ति मधुररसः रसस्य अलौकिकत्वं च इति एते विषयाः दार्शनिकदृष्ट्या प्रश्नभक्तिदृष्ट्या अनेन अत्र प्रतिपादिताः। कपिलदेव ब्रह्मचारी अस्यैव अनुयायी वर्तते। तस्यापि भक्तिरस विमर्शः इति ग्रन्थः वर्तते। अयं ग्रन्थः भक्तिरसार्णवम् अनुहरति। कपिलदेव ब्रह्मचारिणा एतत् मन्तव्यं वर्तते यद् ऋग्वेदस्य विष्णुसूक्ते भजामहे विष्णुमिति किञ्चित् भजामहे इति पदं प्रयुक्तं तेन भक्ते प्रतिपादनं तु ऋग्वेदे एव विहितम् इति असौ अभिप्रैति। तेन यज्ञयागादयः इज्जा यद् वर्तते वैदिकी इष्टिर्वा वर्तते सोऽपि भक्तेरेव प्रकारः इति अस्य मन्तव्यं वर्तते। रेखानसागमे भक्तितत्त्वस्य कथं प्रतिपादनं विहितं जयाख्य संहितायां भक्तिस्वरूपं कथं प्रतिपादितम् इति ऐतिहासिकीं पद्धतिम् आदाय निरूपणं विधाय अनेन शाण्डिल्य भक्ति सूत्र शंकराचार्य रामानुज वल्लभ रूप गोस्वामी गोपदेव प्रभृतयः ये शास्त्रकाराः सन्ति तेषां ग्रन्थानां परिशीलनं कृत्वा भक्तेः स्वरूपं भक्तिरसस्य च निरूपणं विशदं निरूपणम् अनेन विहितम्। शिवजी उपाध्यायः काशी निवासी पंडितः आसीत्। साहित्य संदर्भः इति अस्य ग्रन्थः वर्तते। सौंदर्य विषयकोपि अस्य ग्रन्थः वर्तते। सौंदर्यानुभूति विषयकः। साहित्य संदर्भे रसतत्व विमर्शः, काव्य स्वरूप विमर्शः, काव्ये धर्मी भाव विमर्शः इति एतादृशाः विमर्शाः सन्ति। प्रायशः 8 विमर्शेषु अयं ग्रन्थः विभाजितः। साहित्य विषये तत्र सौंदर्य
सौन्दर्यानुभूतिविषये केचन विचाराः अनेन प्रकटिताः। मोक्षसाधनं साहित्यं कथं भवति इत्यपि एतादृशः विचारः अनेन विहितः। रसबिहारी द्विवेदी प्रसिद्धः शास्त्रकारः वर्तते आधुनिकसंस्कृतसाहित्ये, अनुसन्धातापि अयं वर्तते आधुनिकसंस्कृतसाहित्यविषये। अस्य काव्यशास्त्रीयं ग्रन्थद्वयं ज्ञायते, नव्यकाव्यतत्त्वमीमांसा, काव्याधिकरणानुभूतिविमर्शश्च इति ग्रन्थद्वयम् अस्य ज्ञायते। अनेन रहस्यविहारी द्विवेदिना समेषामपि विषयाणां साम्प्रतिक परिस्थितिदृष्ट्या युगानुकूलो वा विचारः विहितः। तत्र काव्यप्रयोजनं, काव्यहेतुः, काव्यलक्षणम् इति एतेषु विषयेषु नवीनानि लक्षणानि अनेन प्रतिपादितानि। काव्यकोटीनां नवीनकाव्यकोटीनाम् अनेन समावेशः तत्र विहितः। तासु काव्यकोटिषु विमानकाव्यम् इति नवीना कोटिः अनेन समावेशिता। बिम्बविधानं यथा अमरनाथ पाण्डेयस्य ग्रन्थे इमेजरी इति पदार्थस्य काव्यबिम्बस्य वा विवेचनं विहितं। पाश्चात्यानां बिम्बसिद्धान्तो यः वर्तते तत्र बिम्बस्य किं स्वरूपम् इति विचार्य संस्कृतकवितासु संस्कृतसाहित्यशास्त्रे वा बिम्बसिद्धान्तस्य व्यवस्थापनं कथं भवेत् इति विचारः अनेन विहितः। प्रतीकशास्त्रं, प्रतीकविधा अस्यापि विचारः अनेन विहितः। सिम्बोलिजम् इति यद् भवति साहित्ये तस्यापि विचारः अनेन विहितः। रससिद्धान्ते, रससिद्धान्तनिरूपणे प्रक्षोभरसः इति नवीनः रसः अनेन परिकल्पितः। वस्तुतः भोजेनापि सरस्वतीकण्ठाभरणे क्षोभरसस्य स्थापना कृता, किन्तु आधुनिके साहित्ये विशिष्य एतादृश्यः रचनाः भवन्ति यैः चित्तं क्षुब्धं भवति, तेन प्रक्षोभो रसः तत्र भवति इति परिकल्पना अनेन कृता। सोदाहरणं प्रक्षोभरसस्य विभावानुभावसञ्चारी भावाः तत्र के भवन्ति इति विचारः अनेन विहितः। राष्ट्रभक्तिरसः, अयमपि रसः, नवीनः रसः अनेन स्थापितः। एवं च अनुकृतिकाव्यं, पेरोडी, नभोनाट्यम्, आकाशवाणीरूपकं, रेडियोरूपकं वा, एवमेव बिल्वपत्रं, हाइकू, काव्यं, श्रीजोकाव्यं, लघुबिम्बकाव्यं, मोनो इमेज पोएट्री इत्येतादृशीनां नवीनानां विधानां लक्षणानि, उदाहरणानि च अनेनापि रहस्यबिहारी द्विवेदिनापि निर्धारितानि उदाहरणानि तत्र नवीनानि सन्ति। अभिनवकाव्यालङ्कारसूत्रं मम वर्तते। लोकानुकीर्तनं काव्यम् इति तत्र सूत्रं वर्तते। लोकस्य अनुकीर्तनमेव काव्यं। लोकस्तु त्रिविधः, आदिभौतिक, आदिदैविक, आध्यात्मिक इति त्रिधा भेदेन। तत्र आदिभौतिक, आदिदैविक, आध्यात्मिक इति विश्वतृतीयोन्मीलन पुरस्सरं यद् अलङ्कारतत्त्वं भवति काव्ये भूषणवारण पर्याप्त्याधायकं, तस्य तत्त्वस्य विवेचनम् अत्र विहितम्। अलङ्कारः काव्यजीवनम् इति अत्र सूत्रम् उपन्यस्तम् इति अयं ग्रन्थोऽपि सरलतया प्राप्यते, सटीकम् अपि उपलभ्यते। अलङ्काराः अस्मिन् ग्रन्थे आभ्यन्तराः बाह्याश्च इति द्विधा अलङ्काराः व्यवस्थापिताः। तेषामपि सङ्घटनाश्रिताः, विरोधमूलकाः, औपम्यमूलकाः, वृत्तिमूलकाः इति चतस्रः कोटयः परिकल्पिताः। इति नवीनं विभाजनम् अलङ्काराणां कृतम्। उदाहरणानि नवीनसाहित्येभ्यः दत्तानि, पाश्चात्य साहित्येभ्योऽपि उदाहरणानि अत्र दत्तानि। नवीनविधानामपि लक्षणानि अत्र कृतानि। नवीनानां बहूनाम् अलङ्काराणाम् अत्र परिकल्पना कृता, यथा प्रेमा, आह्लादः, विषादनं, विभीषिका, व्यङ्ग्यं, कौतुकं, जिजीविषा, अहङ्कारः, स्मृतिः, साक्ष्यम्, उदात्तम् इति आभ्यन्तराः अलङ्काराः अत्र प्रतिपादिताः। अन्यथा करणं, छाया, जातिः, अतिशयः, विरोधः इति एतादृशाः बाह्यालङ्काराः अत्र प्रतिपादिताः। नवीनं प्रस्थानं किमपि अत्र निर्मितम् इति वक्तुं शक्यते। नवीनाः विधाः अपि अत्र लक्षणगोचरं भवन्ति। अभिनवकाव्यालङ्कारसूत्रे गजलगीतिः, समस्या, निबन्धः, उपन्यासः, संस्मरणं, रेखाचित्रं, जीवनचरितं, यत्र पेन पिक्चर, बायोग्राफी, मेमोयर्स इति, ऑटोबायोग्राफी, यात्रावृत्तं, ट्रेवलॉग इति यानि नवीन साहित्य प्रकाराणि सन्ति। संस्कृतेपि एतेषाम् इदानीं निबन्धनं भवति नवीनैः गद्यकारैः, पद्यकारैर्वा एतादृशीनां नवीनविधानां प्रयोगः क्रियते। संस्मरणानि लिख्यन्ते,
तत्र जीवनचरितं लिख्यते, आत्मकथापि लिख्यते इति या नवीना विधाः आधुनिके साहित्ये आगताः तासां नवीनविधानां विचारं कृत्वा विवेचनम् अत्र कृतं वर्तते। अन्तिमः ग्रन्थः वागीश्वरीकण्ठसूत्रम् इति हर्षदेवमाधवस्य वर्तते। अयमपि अत्यन्तमेव मौलिकः ग्रन्थः वर्तते। तत्र षट् प्रकरणानि सन्ति। वाक्तत्त्वपद्मरागः, अर्थतत्त्वमौक्तिकं, बिम्बतत्त्वपद्मरागः, नव्यपरिभाषा तत्त्वेन्द्रनीलमणिः, रसतत्त्वविद्रुमम्, अलङ्कारतत्त्वप्रवालम् इति षट्सु प्रकरणेषु वागीश्वरीकण्ठसूत्रे नवीनाः या प्रवृत्तयः आधुनिके साहित्ये परिलक्ष्यन्ते तासां नवीनप्रवृत्तीनां सर्वथा नवीनः विचारः अनेन हर्षदेवमाधवेन विहितः। मार्क्सवादः, अतियथार्थवादः, सर्रियलिजम्, एकबिम्बात्मकः एकबिम्बात्मकं काव्यं, मोनो इमेज पोएट्री, दलित विमर्शः, स्त्री विमर्शः इति नवीनाः या प्रवृत्तयः सन्ति, नवीनाश्च वादाः आधुनिके साहित्ये ये स्थाप्यन्ते तेषां नवीनवादानां तासां नवीन प्रवृत्तीनां च विवेचनम् अनेन कृतम् इति दुर्लभं विवेचनम् अस्य वर्तते। लोकलोकोत्तरपूर्ववर्णनक्षमं कविकर्म काव्यम् इति अस्य लक्षणं वर्तते काव्यस्य। तत्रापि नवीनता वर्तते। लोकस्य वर्णनमपि काव्यं, वर्णनमपि काव्यम् इति उभयमपि अत्र समावेशितम्। तत्र मैत्री करुणा मुदिता उपेक्षाश्च इति चतस्रः दशाः काव्यरचना प्रक्रियायाः अनेन प्रतिपादिताः। तत्रापि नवीनता वर्तते। ललिता सहस्रनाम इति यः ग्रन्थः प्राचीनः वर्तते देव्याः स्तुत्यात्मकः, तस्मिन् ग्रन्थे मैत्री करुणा मुदिता उपेक्षा इति साधकस्य चतस्रः दशाः प्रतिपादिताः। तो काव्यसाधनायामपि काव्यसाधकस्यापि कवेरपि काव्ययात्रायाम् इमाश्चतस्रः दशाः भवन्ति काव्यरचना प्रक्रियायाः इति हर्षदेवमाधवेन अत्र प्रतिपादितं। यद् लोकम् उपजीव्य काव्यं रच्यते तत्र मैत्रीमयं काव्यं भवति। लोकम् उपजीव्य यत् काव्यं रच्यते तद् मैत्रीमयं भवति, करुणामुदितापेक्षामयमपि भवति इति अस्य तत्र मन्तव्यं वर्तते। लोकोत्तरं यत् काव्यं वर्तते तत् केवलं मुदितामयं वर्तते इति अनेन तत्र स्थापितम्। एवं च प्रायशः ये मुख्याः ग्रन्थकाराः आधुनिके संस्कृतकाव्यशास्त्रे वर्तन्ते तेषां मया विवेचनं विहितं। तत्र नवीनाः याः प्रवृत्तयः परिलक्ष्यन्ते यान् विचारान् आदाय नवीना सरणी अनुसन्धानस्य निर्मातुं शक्यते। आधुनिके संस्कृतसाहित्यशास्त्रे नवीनं किम् इति विचारे क्रियमाणे अनुसन्धातृभिः इयं नवीनता नवोन्मेषः आधुनिकसाहित्यशास्त्रस्य विचारणीयः। तत्र पाश्चात्यकाव्यशास्त्रेण तुलनात्मकम् अध्ययनमपि कर्तुं शक्यते। यथा हर्षदेवमाधवेन पाश्चात्यकाव्यशास्त्रस्य नैकेषां सिद्धान्तानां समाहारः समन्वयः स्वकीये काव्यचिन्तने विहितः। यथा वा ब्रह्मानन्दशर्मणा वाममार्गः यः साहित्यशास्त्रे वर्तते, वामपन्थ विचारधारा या वर्तते आधुनिके साहित्ये तस्याः विनियोगः संस्कृतकाव्यशास्त्रे विहितः इति नवीना या दिशा उन्मीलिता भवन्ति ताः नवीनाः दिशा आदाय अनुसन्धानं कर्तुं शक्यते। एका नवीना दिक् सौन्दर्यशास्त्रं वर्तते। सौन्दर्यमिति तत्त्वं प्राचीन वाङ्मयेपि विचारितं, किन्तु एस्थेटिक्स् सौन्दर्यशास्त्रम् इति नवीना विषयः इदानीं वर्तते। आधुनिके काव्यशास्त्रे सौन्दर्यानुभूतिः पृथक्तयापि विचार्यते, स्वतन्त्ररूपेणापि सौन्दर्यशास्त्रमधिकृत्य ग्रन्थाः काव्यशास्त्राचार्यैः आधुनिकैः लिखिताः। तेषु आचार्य रेवाप्रसाद द्विवेदिनः सौन्दर्यपञ्चाशिका इति ग्रन्थः अत्यन्तमेव प्रौढः ग्रन्थः वर्तते। गोविन्दचन्द्र पाण्डेयस्य सौन्दर्यदर्शनविमर्शः ग्रन्थः अत्यन्तमेव गम्भीर आलोडन विलोडन पुरस्सरं प्रणीतः अयं ग्रन्थः वर्तते। तेन सौन्दर्यस्य कोटयः, सौन्दर्य तत्त्वस्य ऐतिहासिकविकासः, संस्कृते सौन्दर्यस्य च कः सम्बन्धः इति विषयाः अत्यन्तं दार्शनिकशैल्या अत्र प्रतिपादिताः सन्ति। इति नवीनाः दिशाः अनुसन्धानस्य आधुनिककाव्यशास्त्रे अस्माभिः परिज्ञायन्ते। तेन अनुसन्धातृभिः
विचारः तथा करणीयः इति उक्त्वा अत्रैव विरमामि। सर्वेभ्यः धन्यवादान् वितरामि। सर्वेभ्यो नमः।